श्रीगणेशाय नमः। अथ श्री शनिस्तोत्रम्। ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनाद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वनन्तर्दशासु च यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रम् सर्वकामफलप्रदाम् क्रोडं नीलाञ्जनप्रख्यं नीलजेमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामिनी चैव कंकाले कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुखसौभाग्यं वर्धते। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम् नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसार जनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदं पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत्। सौवर्णरूप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य महात्म्यात् राहुपीडा विनश्यते
रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थ सराहुः प्रियतां मम। गौतम उवाच मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्यतमं केतोः ब्राह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृतकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशस्ते महाक्रूरः सर्वोपद्रवकारकः पर्वकाले पीडयन्ति दिवाकरनिशाकरो। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदते। कुलुक्थधान्ये विलिख्येत षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं क्षोत्रियं शान्तं पूजयित्वा कुटुम्बिनम्। केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपयन्ते नरोत्तमः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। दधि शङ्खतुषाराभं शिरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। धरणी गर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गो कलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। हिमकुन्दमिडालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रो
विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेत्तु स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवः तः सर्वः प्रशमं यान्ति व्यासो ब्रूते न संशयः। ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनाद्युतिः 12 नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वनन्तर्दशासु च यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदाम्। क्रोडं नीलाञ्जनप्रख्यं नीलजेमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामिनी चैव कंकाले कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा। नामानि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुखसौभाग्यं वर्धते। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम् नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसार जनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदं पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत्।
सौवर्णरूप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य महात्म्यात् राहुपीडा विनश्यते। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः स राहुः प्रियतां मम। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्यतमं केतोः ब्राह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशस्ते महाक्रूरः सर्वोपद्रवकारकः पर्वकाले पीडयन्ते दिवाकरनिशाकरो। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदते। कुलुक्थधान्ये विलिख्येत षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरो केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं क्षोत्रियं शान्तं पूजयित्वा कुटुम्बिनम्। केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपयन्ते नरोत्तमः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। दधिशङ्कुतुषाराभं शिरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। हिमकुन्दमिडालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं
रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रो विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवः तः सर्वः प्रशमं यान्ति व्यासो ब्रूते न संशयः। ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनाद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वनन्तर्दशासु च यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदाम्। क्रोडं नीलाञ्जनप्रख्यं नीलजेमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामिनी चैव कंकाले कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा। नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुख सौभाग्यं वर्धते। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम् नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसार जनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदं पृथिव्यां ब्रह्मपीडां च
गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत् सौवर्णरूप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य महात्म्यात् राहुपीडा विनश्यते रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थ स राहुः प्रियतां मम। गौतम उवाच मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्यतमं केतोः ब्राह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृतकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशस्ते महाक्रूरः सर्वोपद्रवकारकः पर्वकाले पीडयन्ति दिवाकरनिशाकरो। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदते। कुलुक्थधान्ये विलिख्येत षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येत् च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं क्षोत्रियं शान्तं पूजयित्वा कुटुम्बिनम्। केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपयन्ते नरोत्तमः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। दधि शङ्खतुषाराभं शिरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। धरणी गर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गो कलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमिडालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं
चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलासपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसुमाहितः दिवा वा यदि वा रात्रो विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद् स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवः तः सर्वः प्रशमं यान्ति व्यासो ब्रूते न संशयः ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनाद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वनन्तर्दशासु च यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदाम् क्रोडं नीलाञ्जनप्रख्यं नीलजेमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनि नामानि प्रातरुत्थाय यः पठेत् तस्य सौरेः कृता पीडा न भवति कदाचन ध्वजनी धामिनी चैव कंकाले कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुख सौभाग्यं वर्धते नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम् नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसार जनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके
दशमेकादशे चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदं पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत् सौवर्णरूप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य महात्म्यात् राहुपीडा विनश्यते रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थ स राहुः प्रियतां मम। गौतम उवाच मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्यतमं केतुः ब्राह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृतकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशस्ते महाक्रूरः सर्वोपद्रवकारकः पर्वकाले पीडयन्ते दिवाकरनिशाकरो। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदते। कुलुक्थधान्ये विलिख्येत षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं क्षोत्रियं शान्तं पूजयित्वा कुटुम्बिनम्। केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपयन्ते नरोत्तमः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। दधिशङ्कुतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। हिमकुन्दमिडालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्।
नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलासपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रो विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेत्तु स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवः तः सर्वः प्रशमं यान्ति व्यासो ब्रूते न संशयः।